ओम श्री गुरुभ्यो नमः। स्टार्ट रचित। ओम श्री गुरुभ्यो नमः। अथ श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तं तथा कृपयाविष्टमश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यमुवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनायुष्टमस्वर्ग्यमकीर्तिकरमर्जुन। क्लैब्यमास्मगमः पार्थ नैतत्त्वय्युपपद्यते। क्षुद्रं हृदय दौर्बल्यं प्रोतिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन। इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं वैक्ष्यमपीह लोके। हत्वार्थकामांस्तु गुरूरिहैव भुञ्जीय भोगान् सप्रतिग्धान् चैतद्विन्मः कतरन्नो गरीयो यद्वा जयेम जग्विदुः यानेव हत्वा न जिजीविषामः। ते अवस्थिता प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभावः। पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे। शिष्यस्तेऽहं चादिमां त्वां प्रपन्ने न हि प्रपश्यामि ममापदव्यात्। यच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपात्मं वृद्धं राज्यं सुराणामपि चाधिपत्यं संजय उवाच मुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्यैति गोविन्दं मुक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवान् उवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादां च भाषते। गतासु न गतासूंश्च नानुशोचन् पण्डिताः। न त्वेवाहं जातुनासं न त्वं नेमे जनाधिपाः। न चैव न भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः सांस्थितिक्षस्व भारत। यं हि न व्यथयन्त्येते पुरुषं पुरुषस्य समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते। नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः शनयोस्तत्त्वदर्शिभिः। अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्भ्यस्व भारत। य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्ति न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः। अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे कथं वेदा विनाशिनं नित्यम् येनमजमव्ययम्। कथं स पुरुषः पार्थ घाति हन्तिकम्। ॐ तदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। श्रीकृष्णार्पणमस्तु। Very good. Where are you going?